तथो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो ऋणम् उपागम्या ब्रवीद्रा मम भगवान् ऋषिः राम रा... त्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्य विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष भ्र ः महेन्द्रो धनदः कालो यमः सोमो या पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा सुवर्णसदृशो वानुर्विश्वरेतादिवाकर हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मन्मतः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्य हो पिंगन ह सर्व तापन विश्वो महातीजा रक्त ह सर्व नक्षत्र ग्रह ताराना मधिपो विश्व भावना तेजस्वी द्वादशात्मन तीज स्वी द्वादशाप नमः पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सा पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः ज्योतिषाम्पतये नमः तप्तचामीकलाभाय वह्नये विश्वकर्मणे नमस्तमोऽनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष मयि तदेव सृजति प्रभुः पायत्येष तपत्येष शा, वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। फलश्रुतिः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाभाहो जगामच यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जत्वा तु परं हर्षमवाप्तवान् त्रिराचं धनुरादाय वीर्यवान् रावणं प्रेक्ष्य ऋष्ट्वात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावधे वधे तस्य धृथो भवद् रामं मुदितमना परं प्रहष्यमाणः निशिचरपतिसंरक्षयं विदित्वा सुरगण